गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोरऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स्वयेष रुद्रो देवता अग्निकृतजलमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवेद दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च विरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च सर्वकृत्वात्मने करकलकरपुष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचायोऽहम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने हस्ताय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोदाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्याये दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डम् व्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालास्तबद्धाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासुरलितमुषशाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रलोक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो वैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामतदे नमः। या तयुषः शिवतमा शिवम् बभूव देधनुः शिवा च रम्या यातभतया न रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिध्वराम् कुरुमाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वागिरिशाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्याभिषक् अहेवश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखम् हेरयीमहे असंयाभसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वा भूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमञ्चधन्वनस्त्वमभयोरार्तियोर्जाम् याश्च देहस्तैः बह्पराता भगवो बपा
अवदत्यधनुष्वकम् सहस्राक्षसते शुधे निशीयशय्यानाम् मुखा शिवो नः सुमना भव विज्यन्धनः कपद्दिनो विषय्यो बाणवागुम् भुता अनेसङ्घस्येषव आहुरस्य निषङ्गधिः याते हेतिर्मेढुष्कमहस्ते बभूवते धनुः तयास्मानुष्कतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानागताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् नवधन्वने परिते धन्वनो हेतिरस्मान्वृणक्युभिश्वतः अघोययुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिवाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय धर्मेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय श्रीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्येत्यैकदाम् पतये नमो नमो रुद्राय तथाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय पतये वृक्षाणाम् पतये नमो नमो भन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भवन्तये वार्यवस्तुताय औषधीनाम् पतये नमो नम उच्चैर्भोगाय कन्दयते पत्तीनाम् पतये नमो नमः कृत्स्रवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय व्याधिन व्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिने सेनानाम् पतये नमो नमो निषङ्गिन युषिवते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायूनाम् पतये नमो नमो निजेतवे परिचरायारण्यानाम् पतये नमो नमः श्रुकामिभ्यो युधागम् सद्भ्यो विष्णदाम् पतये नमो नमो शिवद्भ्यो नक्तञ्जलध्वप्रकुञ्चानाम् पतये नमो नम उष्णीषिणे गिरिजराय कुञ्चानाम् पतये नमो नम विष्णुभ्यो धन्वामिभ्यश्च वो नमो नम आदन्वाणेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयक्षभ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आजीवेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपरिभ्यश्च वो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यश्च कुम्भकेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यस्त्वङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निधारेभ्यश्च वो नमो नम इषुभ्यो धन्वभ्यश्च वो नमो नमो मृगयुभ्यश्वरेभ्यश्च वो नमो नमस्वभ्यश्च वरेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः प्रवर्तिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मेघुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे
जिगाय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वस्त्रण्याय च नमः स्रोतस्याय च वीर्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमो उर्भल्याय च खल्याय च नमः श्रोत्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च सुरधाय च नमः शूराय चामभिन्नते च नमो भर्मिले च वरोधिने च नमो बिल्मिले च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमस्तीक्ष्णे सुवेदाद्भिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पक्षाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नार्याय च वैशन्ताय च नमः कूप्याय च भक्ष्याय च नमो वर्ष्याय च भर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तीक्षाय च कूर्याय च नमः कार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शिष्याय च धेन्याय च नमः शिखज्याय च प्रवाह्याय च रमयेण्याय च प्रबध्याय च नमः कृगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्थल्याय च गेह्याय च नमः कात्याय च वरेष्ठाय च नमो तुलय्याय च निवेष्ट्याय च नमः पागन्धव्याय च रजस्याय च नमः शुष्क्याय हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्याय च धूर्याय च नमः पन्याय च वन्नसज्जाय च नमो मकरमाणाय चाभिघ्नते च नमः आख्यतते च प्रक्षितते च नमो मह्येभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्भक्तेभ्यो नमः आनिर्हतेभ्यो नमः आमलीभक्तेभ्यः द्रापे अन्धसत्पते नरिद्धन्येलोहिता येषां मरुषाणामेषां पशूनां माधेर्मा रोमो येषां किञ्चनाममद याते रुद्रशिवातनोः शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दयानामृजीवसे इमागं रुद्राय तमसे कभज्जने क्षयद्वीराय प्रभरामहे मदिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननादरम् मृणाना रुद्रोदनामयस्कृधिक्षयद्वीराय नमसा विधेमते यच्छञ्जयाश्च मनुरायजेभिता तदस्यामतमरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानमुखरन्तमुतमानवुक्षितम् मानोभिः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानसोदेकनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभानिनोमधीर्हविष्मन्तो नमसा विधेमते आराट्टे गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्रभस्मेते अस्तु रक्षाय मोऽधिजरेव ब्रूह्यथा जनः शर्मयच्छद्विवर्हाः स्तुहि श्रुतङ्गत्तसदं युवानं मृगन्न भीममुपहर्तृमग्रम् मृडाय हृद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणत्वपरित्रेषस्य दुर्मतिरथायोः
अवस्थिरामघवभ्यस्वमेध्वस्तोकायतनयाय मृडय निधृष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचरपि नाकम् बिभ्रदागैः विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यभस्मन्निपपन्तु ताः सहस्राणि सहस्रधा बाहवोस्तव हेतयः तासामीशानो भगवः पराचीहामुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागम् सहस्रयो जने मधन्वानि तन्मसि अस्मिन्महत्यन्धवेऽन्तरिक्षे भवा अधि नीलग्रीवास्य दिगण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवास्य दिगण्ठादिवगम् रुद्रागुपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिधासः कभर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथिरक्षय ऐलभृगायव्युधः ये तीर्थानि प्रचलन्ति शुरावन्तो निहङ्गिनः य एतावन्तस्तभूयागुंसस्तदिशो रुद्राविरस्थिरे तेषागम् सहस्रयो जने अधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामह्नम् वारो वर्षमिषभस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशोदेचेर्दशोर्ध्वास्तेभ्यो नभस्तेनो मृळयम् भगेयम् विष्मायश्च नोद्वेष्टिदम् भोजम् भेदधामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् भृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतम् पाशामृत्योमर्त्याय हन्तवे पानयज्ञस्य मायया सर्वानवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः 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 अग्ना विष्णो सजाशसेवा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे बाणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च महायुश्च मे जरा च आत्मा च मे तनोश्च मे जन्मज मे वन्मज मे च मे स्वानि च मे पुरोगंश च मे शरीराणि च मे ज्येष्ठम् च महाधिपत्यम् च मे मन्युश्च मे भामश्च मे वश्च मे म्भश्च मे देवा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राभिया च मे वृद्धम् च मे वृद्धिश्च मे भक्तिम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे कृषिश्च मे क्रीडा च मे बोधश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च मर्धम् च मर्धिश्च मे क्लुप्तम् च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रशोश्च मे क्षीरम् च मे लयश्च मरतम् च मे मृतम् च मे ऋक्मम् च मे रामयश्च मे जीवातुश्च मे दीर्घायुत्वम् च मे न मित्रम् च मे भयम्
शयनं च मे सुतं च मे शयनं च मे सूषा च मे सुदिनं च मे ोच्च मे गौरराज मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शग्भिश्च मे समेदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मौद्भिर्यं च मे रयश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भोजश्च मे पूर्णं च मे पूर्णतरं च मे क्षयश्च मे कूजवाश्च मे अन्नं च मे क्षुश्च मे विहयश्च मे जवाश्च मे माषाश्च मे किलाश्च मे मुद्राश्च मे खल्वाश्च मे गोधूमाश्च मे मधुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे दीवाराश्च मे अस्माच मे मृत्तिकाच मे घरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीलं च मे प्रभश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे वीरुधश्च मौषधयश्च मे कृष्णभज्यं च मे कृष्णभज्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वृत्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसुश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मयेमश्च मयितिश्च मे गतिश्च मे अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे हित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे त्वष्टा च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विष्णुश्च महीन्द्रश्च मे श्वरो च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे ज्योश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे मूर्धा च महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अपुंसश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च उपापुंसश्च मे अन्तर्यामश्च महेन्द्रमायमश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्धीरमाग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्राश्च मे विघ्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पदीयाश्च मे माहेन्द्रश्च आदित्यश्च मे सावित्रश्च मे स्वदश्च मे पौष्णश्च मे पात्रेपदश्च मे हानीयो जनश्च मे सिद्धश्च मे बर्हिश्च मे वेदिश्च मे धिष्णयाश्च मे सृजश्च मे जमदाश्च मे ग्रावाणश्च मे स्वरवश्च मौपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायुव्यानि च मे भूतभृत्य महाधमनीयश्च महाग्नेयेद्धं च मे हरिद्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे भजनाश्च मे वमृधश्च मे स्वनागारश्च मे अग्निश्च मे धर्मश्च मेऽर्कश्च मे सोजश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे ज्योश्च मे ऋक्वरीरङ्गुलयाभिषश्च मे यज्ञेन कल्पन्तामृश्च मे सामच मे स्तोमश्च मे ययुश्च मे दीक्षा च मे तपश्च मरुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रियविश्च मे प्रियवी च मे नित्यवाच मे नित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे पष्ठवाच मे पष्टौही च ममुक्षा च मे वशा च वर्षभश्च मे वेहश्च मे लड्वाञ्च मे धेनुश्च महायज्ञेन कल्पतां प्राणायज्ञेन कल्पताम् अपानायज्ञेन कल्पतां ज्ञानायज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनोयज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मायज्ञेन कल्पतां यज्ञायज्ञेन कल्पताम् एकादश मे तिस्रश्च मे पञ्चदश मे सप्तदश मे नवदश मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे
चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मेष्टाचत्वारिंशश्च मे वाजश्च प्रथमश्चापितश्च क्रतुश्च समश्च मूर्धायं यस्यश्चाञ्चायनश्चाञ्चश्च भौवनश्च भुवनश्चाधिपतिश्च ृहस्पतिरुद्धामदानिषद्विश्वे देवासो प्रवाजः प्रतिमाजन्मायुर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमदेयं देवेभ्यो वाचमुद्यागं शुश्रूषेण्यां मनुष्येभ्यः मा देवावन्तु शोभायै पितरो न वदन्तो ॐ शान्तिः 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 संयोरामणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नास्तु द्विपदे सञ्जतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो भृत्वा अर्चतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः विरन्धेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामद शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातोच्चरिष्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुद्धः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं पशुम् तञ्जज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषराज्यम् वसोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यास्तये तस्माद्यज्ञात् सर्वहुतः अर्धस्वामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजायत तस्मादश्वा अजायन्त ये देशो भयाततः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यदधुः प्रतिधाव्यकल्पयन् मुखं किमस्य कौ बाहो त्वाभोरूपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्या आसीदन्तरिक्षम् श्रीष्णाद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकान् अकल्पयन्
वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुयासे धाता पुरस्ताद्यमुदा जहार शत्रः प्रविद्वान् प्रतिशस्यतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोतः पृथिव्यैरथाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था युज्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमाना बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति मेधसः यो देवेभ्यः आगमति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः समारुजाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवाग्रे तदब्रवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीचरे लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तदच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां प्रथमभ्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् तां स्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं वृत्तां तर्पयन्तीं पद्मे स्थितां पद्मवह्नां तामिहोपह्वये श्रियम् चन्द्रां प्रभासाञ्जसदाज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे निश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधदैवः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतुमां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुद्धिं ददातु मे श्रुतिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नदमे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरीषीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्
मनसः काममागोजं वाचः सत्यमहीमहे पशूनागं रूपमन्नस्य महिश्रीश्रयतां यशः सद्दमेन प्रजा भूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपःसृजन्तस्निग्धानि चित्रीकवस मे गृहे निजदेवीं मातरं दुर्जं वासय मे कुले आर्द्रां पुष्करिणीं पुष्ट्यं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मानुविन्देयं पुरुषानहम् यस्य यः प्रयता भूत्वा जुहुयाराज्यमन्नहम् श्रियः पञ्चदशग्रञ्जः श्रीकामस्ततदञ्जपेद आनन्दः कर्तमश्चैव चित्रेत इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवदेवता पद्मानने पद्मभूरो पद्माक्षी पद्मसम्भवे त्वं भयस्तपद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि अनदायि महाधने धनं मे दुषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तिष्वाजा विगोरधम् प्रजानां भवति माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमेश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं मुदुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैरदेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्तु कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षं सुते विभावरिदिवो अभ्रश्च विद्युतः सोऽहं तु सर्वबीजान्यपब्रह्मद्विषोऽजिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं महीनं निधत्स्व यासा पद्मासनस्था विपुलगतिमती पद्मपद्मायताक्षी गम्भीरा वत्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैस्माविवाहेमम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा मुद्राङ्करैर्वहन्तीं कमलासनस्थाम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि
तन्नो लक्ष्मीः प्रचोदयात्। पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रतिशस्यतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वं नारायणकं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः यच्च किञ्चिज्जगत्सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चाप्यधोमुखम् अधो निष्ट्याविधस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगं शिलाभिस्तुलं वत्याकोशसन्निभम् तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानद्यर्विश्वार्चर्विश्वतो मुखः तोग्रभग्विभजन् तिष्ठन्नाहारमजरः कविः हिरण्योर्ध्वमधशायीरश्मयस्वस्य सन्तता सन्तापयति स्वं देहमापादतलमस्वगः तस्य मध्ये वह्निशिखा अनीयोऽर्धाव्यवस्थितः नीलतो यदमध्यस्ताद्विद्युल्लेखे बभास्वरा नीवारसोगवत्तन्वीपीताभास्वच्चणोपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मकविवः स हरिश्चेन्द्रस्वोत्तरः परमस्वरात् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वैकपन्नपामायतनम् आयतनवान् भवति यो मश्यतपद आयतनं वेद आयतनवान् भवति आपो वा अमश्यतपद आयतनम् आयतनवान् भवति य एवं वेद
योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति किं तद्विष्णोर्बलमाहुः कादीप्तिः किं परायणम् एतो यद्धारयद्देवः वेगति रोदसी बुभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातो कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तस्य रतिभूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्म त्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसो मृगं ब्रह्म भूर्भुवस्सु भरोम् अथैनं विष्णवे जनं निर्वपदे यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठते प्रजोगे विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधराम्
त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौभाषभीतिमुद्राङ्करैर्वहन्तीं कमलासनस्ताम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीणाम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गको स्थापयति पाणिमन्त्रं पवित्रम् सज्जोजातं प्रपद्यामि सज्जोजाताय वै नमो नमः भवे भवेनादिभवे भवस्वमाम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो ममोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशिर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्
वज्रनखाय विद्महे तीक्ष्णदुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे आलीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम् ॐ शान्तिः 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 सर्वे जनाः सुखिनो भवन्तु हरिः ओम्।